भवतां च भवतीनाम् अद्य दिवसस्य कलापशालायां हार्दिकं स्वागतमस्ति। अधुना वयम् अस्माकं न न अधुना न वयम् अधुना वयम् अस्माकं शृङ्खलायाः समाप्तिमध्ये एव स्मः। यतो वयं सर्वे जानीमः, अद्य अस्माकं नवरात्रस्य नवमः दिवसः अस्ति। नवम दिवसे वयं माता मातरं सिद्धिदात्रीं नमामः। माता सिद्धिदात्रीं प्रणमामः। मित्राणि, अधुना 8 दिवसपर्यन्तं वयं साधना कृतवन्तः। अधुना सिद्धिः भविष्यति, साधनाया सिद्धिः। अतः अद्य अस्माकं संलापशालायाः नवरात्रिशृङ्खलायाः समापनमपि भवितुं शक्यते इति। अतः वयं सर्वम् अत्र चर्चां करिष्यामः नवमदिवसस्य विषये, किन्तु ततः पूर्वे अस्माकं यः ध्येयमन्त्रम् अस्ति तस्य पाठनं भवेत्। तो कापि कर्तुम् इच्छति वा कोऽपि अस्माकं ध्येयमन्त्रं? तत्पश्चात् वयम् अग्रे चलिष्यामः। सायलां महोदय, भवती कर्तुम् इच्छति वा ध्येयमन्त्रम्? आं महोदय। चित्रकारेण पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये। वन्दे संस्कृतमातरं, वन्दे संस्कृतमातरं। प्रथमं शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति, कुष्माण्डेति चतुर्थकं, पञ्चमं चन्द्रमास्यति, षष्ठं कात्यायनी इति, सप्तमं कालरात्रीति, कालरात्रि च, अष्टकं, अष्टमं नवमी सिद्धिदात्री च, नवदुर्गा प्रकीर्तिताः। अधुना पर्यन्तं वयं सर्वे जनाः एतस्यां संवादशृङ्खलायाम् 8 दिवसपर्यन्तम् अष्टमातुः विषयवार्तां कृतवन्तः। अधुना अस्माकं नवम दिवसः अस्ति। नवम दिवसे वयं सर्वे जानीमः, वयं माता सिद्धिदात्रीं प्रणमामः। अद्य अस्माकं वार्ता माता सिद्धिदात्रेः उपरि एव भविष्यति। वयं यथा पूर्वे अहम् उक्तवान्, यदि अस्माकं चतुर्थ पुरुषार्थान् वयं पश्यामः, धर्म अर्थ काम मोक्षश्च, तत्र धर्म अर्थ काम एते साधनाः सन्ति, मोक्ष साध्यम् अस्ति। तथैव अहं चिन्तयामि, 8 दिवसपर्यन्तं ये अपि अस्माकं मातुः चित्राणि आसन्, ये अपि मातुः रूपाणि आसन्, ते साधन आसन्। अधुना सिद्धिदात्रीरूपेण मातुः रूपम् अस्माकं कृते साध्यं रूपम् अस्ति। अतः यतोहि मातुः सिद्धिदायिनी अस्ति। यदि वयं मातुः चित्रं पश्यामः, मातुः स्वरूपं पश्यामः, तर्हि दृष्ट्वा एव मनसि आगच्छति, मातुः स्वरूपं शुभ्रं रूपमस्ति, निर्मलं रूपमस्ति, कान्तिमयं रूपमस्ति, पद्मासनं रूपमस्ति, शुभ्रवस्त्रधारणं रूपमस्ति। अर्थात् मातुः सम्यक्तया पद्मासने उपविष्टा अस्ति। मातुः वार्ता आगच्छति, यतोहि मातुः नाम्नि एव सिद्धि इति अस्ति, लिखितमस्ति। वयं सर्वे जानीमः यत् हनुमान् आसीत्, तस्य कृते एषा वार्ता बहु सम्यक्तया हनुमान् चालीसा मध्ये वयं वारं वारं पठामः, अष्टसिद्धिनवनिधिके दाता। अर्थात् यः हनुमान् अस्ति सः अष्टसिद्धेः प्रदायकः अस्ति। यदि वयम् अष्टसिद्धीनां विषयवार्तां करिष्यामः, तर्हि अहं केवलं नामानां वर्णनं करिष्यामि, तस्य व्याख्यानम् अस्माकं ये वक्तारः सन्ति ते करिष्यन्ति, नो चेत् अहं करिष्यामि अग्रे गत्वा। अणिमा, महिमा, गरिमा, लघिमा, प्राप्ति, प्राकम्य, ईशित्व, वसित्व इति अष्टः सिद्धयः अस्माकं पुराणेषु, मार्कण्डेयपुराणे विधिवत् रूपेण उक्ताः सन्ति। तो कस्य प्रकार अहम् अत्र अपेक्षां करोमि सर्वे वक्तृभ्यः, कि ते अत्र आगत्य तु मातुः सिद्धिदात्री विषये तु वदिष्यन्ति एव, किन्तु अत्र आगत्य इदमपि वदतु कि भवतः का अपेक्षा अस्ति, भवतः किं प्राप्तुमिच्छति मातुः, भवतः ग्रहणविषयं किम् अस्ति, सिद्धि इत्युक्ते किं, भवतः कृते किम् अस्ति, भवतः व्यक्तिगत अनुभवं किम् अस्ति। यतोहि वयं सर्वे जानीमः यत् किञ्चिदपि पुस्तकानि लिखिताः सन्ति, वा यत् किञ्चिदपि गूगल् मध्ये वा वेब्सैट् मध्ये उपलब्धाः सन्ति, ते ज्ञानं तु सन्ति एव, किन्तु अस्माकं व्यक्तिगत ज्ञानं यत् अस्ति न, तदपि बहु अधिकं महत्त्वपूर्णम् अस्ति। अतः अत्र आगत्य भवन्तः स्वव्यक्तिगत अनुभवमपि अस्माभिः साझां कुर्वन्तु इति मम अद्य दिवसस्य अपेक्षा वर्तते।
अस्तु अधिकं भूमिका निर्माणं विना एव अद्य शृङ्खलायाः प्रारम्भं करिष्यामः। प्रथमे अहं देवाशीष वर्यमपि महोदयं प्रति निवेदनं करोमि। कृपया अत्र आगच्छतु। अत्र आगत्य स्व उद्बोधनं कारयतु। कोऽपि विवक्षु आगतवान् वा? अग्रे आं श्रीमात्रे नमः। मातु दुर्गयाः नवमी नवरात्रस्य अन्तिमदिने यः देवी पूजिता भवति तस्य मातुदुर्गा नवमतम शक्ति इति सिद्धिदात्री इति वर्तते। सर्वविध प्राप्ति प्रदात्री नवरात्रि पूजने नवम्याः पूज्यन्ते। अस्मिन् दिने यः भक्ताः शास्त्रीय संस्कार साहाय्येन पूर्ण भक्त्याः शास्त्रमतानुसारेण यो कोऽपि भक्ताः अत्यंत भक्ति सहकारेण मातुः जगज्जननीं पूजयेत् तस्यः सर्वान् सिद्धीनां प्राप्नोति। न तस्यागम्यं किमपि जगतिं तिष्ठति स जगतः उपरि संपूर्णं विजयं प्राप्नुं शक्तिं प्राप्नोति। तर्हि अस्माकं ज्येष्ठभ्रातु वदति अस्माकं अष्टसिद्धिविषये मार्कण्डेयपुराणस्य अनुसारम् अणिमा महिमा गारिमा लघिमा प्राप्ति प्रकाम्य इषित्व वसित्व च अष्टौ सिद्धाः वर्तते। सिद्धि इत्यस्य को अर्थः? सिद्धि अस्माकम् एकमपि मन्त्रः सिद्धि संवत्सरेण सिद्ध्यं च लभते नात्र संशय। अष्टेभ्यः ब्राह्मणेभ्यश्च अस्माकं संकटनाशन गणेश स्तोत्रं मध्ये वर्तते। जो किमपि स्तोत्र मंत्रः इति सिद्धिः संवत्सरेण सिद्ध्यं च। कोऽपि हि एकसहस्रवारे मन्त्रं जप करणीयं तर्हि सिद्ध्यन्ते इति सिद्धि इति भवति। तर्हि हम अग्रे चलामः। ब्रह्मवैवर्त पुराणे श्रीकृष्ण जन्मखण्डे येषां संख्याम् 18 इति उक्ताः अस्ति। मास्तां सिद्धिदात्री भक्तानां साधकानां च एतानि सर्वाणि उपलब्ध्यं प्रदार्थो समर्था अस्ति। देवी पुराणस्य मते भगवतः सदा संवत्सरशिवः तस्या प्रसादेन एव एताः उपलब्ध्याः प्राप्ताः आसन्। शिवस्य शरीरस्य अर्धभागः देव्याः अभवत्। अतएव सः अर्धनारेश्वर इति नाम्ना जनानां मध्ये प्रसिद्धाः अभवत्। माता सिद्धिदात्री ही सिद्धिप्रदायिनी अस्ति। तस्य वाहनं सिंहः अस्ति। वयं सर्वे जानीमः। सर्वे देवी सिद्धिदात्री पद्मपुष्पे उपविशति। अधः सिद्धिदात्री मातास्य अधोः दक्षिणहस्ते पद्मपुष्पम् अस्ति। मातुः सिद्धिदात्र्याः आशीर्वादं प्राप्तुं सन्ततं प्रयत्नः करणीयम् इति प्रत्येकस्य मानवस्य महत्वपूर्णं कर्तव्यम् अस्ति। सन् सर्वभोगानां भुक्त्या मोक्षं प्राप्तुं शक्नुवन्ति। वयम् अतो हि अहं सिद्धिदात्री मातास्य भक्तिसहकारेण पूजनं कृत्वा तस्य अस्माकं जीवने उत्तरोत्तर फलप्राप्ति अर्थं कामनां वाञ्छामि इति मम उक्त। नमो नमः। यदि किमपि त्रुटि भविष्यति तर्हि क्षम्यताम्। उत्तमं कार्यक्रमं भवान्। संगीता महोदय अहं जातु मैं बोलूं? प्रारंभ करूं मैं?
किम्? ॐ आमां देवी कर्तुं शक्यते। ॐ देवी सिद्धिदात्र्यै नमः। अणिमा महिमा चैव लघिमा गरिमा तथा प्रातिप्राक्यं प्रातिप्राक्यं प्राक् प्राकं प्राकम्य मिश्रित्वं वशित्वं चाष्टसिद्धयः। सिद्धिदात्री सिद्धिदात्री देवीं पूजनं कृत्वा अष्टसिद्धयः लभन्ते। नवरात्र्याः नवम दिवसे दुर्गा मातुः सिद्धिदात्र्याः स्वरूपस्य पूजनं प्रथा अस्ति। सा तस्याः चतुर्भुजाभिः कमलं चक्रं गदा शङ्खाश्च गृहीत्वा पद्मासने वसति। तस्याः वाहनं सिंह एव अस्ति। सृष्ट्याः प्रारम्भे सर्वत्र अन्धकारम् आसीत्। तदा सिद्धिदात्री मात्रा ऊर्जया समस्त वस्तूनि प्रकाशित अभवत्। मात्रा कृपया एव अष्टसिद्धि अर्धनारीश्वर च रूपं प्राप्तवान्। यत् सर्वदेवीनां सर्वाधिक शक्तिशाली रूपं सिद्धिदात्री देवी रूपम् अस्ति इति। धन्यवाद। धन्यवादाः महोदयां प्रति। महोदया संक्षिप्ते एव अस्माकं सम्यक्तया अवबोधनं कारितवती। यथा प्रारम्भे महोदया अष्टसिद्धीनां विषये वार्तां कृतवती च अन्ते आगत्य एषा वार्ता उद्घोषिता कृतवती यत् शिवस्य सर्वं सिद्धिः मातुः एव आगच्छति। अर्थात् शिवस्य सर्वं शक्तिः मातुः एव गृहीता भवति। मित्राणि, अस्माकं भारतीय संस्कृतिषु ये अपि नार्यः सन्ति तेषां कृते वार्ता आगच्छति अर्धाङ्गिनी इति शब्द प्रयुज्यम् अस्ति। अर्थात् ये अपि अस्माकं पत्न्यः सन्ति वा ये अस्माकं मातरः सन्ति ते अस्माकं पितॄणाम् अर्धाङ्गिनी इति शब्देन प्रयुज्यमाना अस्ति। वयं सर्वे जानीमः यत् भिन्न संस्कृतिषु भिन्न विचाराः प्रचलिताः सन्ति एव। यथा वयं जानीमः यत् एकः सम्प्रदायः अस्ति, तस्मिन् सम्प्रदाये कान्ट्राक्ट् इति भवति। अस्माकं कृते विवाह कान्ट्राक्ट् अस्ति और यत्र कान्ट्राक्ट् भवति तत्र तु कान्ट्राक्ट् इत्यस्य खण्डनमपि भवितुं शक्यते। च अहं चिन्तयामि यदि कान्ट्राक्ट् अस्ति तर्हि विवाहः एक बिजनेस् अस्ति, किन्तु अस्माकं समाजे विवाह कोऽपि बिजनेस् नास्ति। न केवलम् एकजन्मनः अपि तु सप्तजन्मः कथा आगच्छति कि सप्तजन्मपर्यन्तं वयं सार्धे निवसामः, एक दूसरे का वयं साथी भविष्यामः च सहायतां करिष्यामः। तो परस्पर सहयोगस्य भावना अपि अस्माकं समाजे वा अस्माकं संस्कृते दृश्यमाना अस्ति। प्रकृतिपुरुषस्य अपि वार्ता एतादृशा एव अस्ति। अर्थात प्रकृतिं विना पुरुषः अर्थः अस्ति च पुरुषं विना प्रकृतिः अपि अर्थः अस्ति। द्वयोः मिलनेन एव प्रकृत्याः वा संस्कृत्याः वा सम्पूर्ण पर्यावरणस्य नेतृत्वं वा सञ्चालनं भवति एव। तो निश्चयेन माता शिवस्य शक्तिः वर्तते। धन्यवादः संगीता महोदय। चिन्तयामि अहं किञ्चित् व्यस्तकारणात् सा बहिर्गतवती। अस्तु, अधुना अग्रे चलनीया। अधुना अहं सायला महोदयां प्रति निवेदनं करोमि, कृपया आगत्य स्व उद्बोधनम् अस्माभिः सह साझां कुर्वन्तु। सायला महोदया, भवत्याः स्वागतमस्ति। नवरात्रस्य नवम्यां वा अन्तिमे दिने पार्वतीदेव्याः आदिरूपां माता सिद्धिदात्रीं पूज्यते। सिद्धिदात्री इत्यर्थः या सिद्धिं वा चमत्कारिक शक्तयः प्रयच्छति। आनन्दितव्यञ्जना कमले उपविष्टा सिंहारूढ़ा माता सिद्धिदात्री चतुर्हस्तेन चक्रं शंखं त्रिशूलं गदं च धारयति। देवी त्रयस्य ब्रह्म विष्णु शिवस्य च प्रजापतिः इति ज्ञायते।
सा तान् क्रमशः जगतः सृष्टिः संरक्षणं विनाशं च कार्याणि दत्तवती। माता सिद्धिदात्री अष्टविधाः सिद्धयः सन्ति। अनिमा महिमा प्राप्तिः प्रकाम्यं गरिमा लघिमा ईशित्वं वशित्वं च। एतैः सिद्धिभिः सह देवी ब्रह्म विष्णु शिवं च स्वकार्यं कर्तुं प्रयच्छत् इति कथ्यते। प्राचीनग्रन्थानुसारं भगवान् शिवः तस्याः देवीतः सर्वाणि सिद्धिप्राप्त्यर्थं तीव्रतपस्यां कृतवान्, या तदनन्तरं तम् अर्धनारीश्वररूपेण परिणत्य शिवस्य अर्धं जातम्। माता सिद्धिदात्री तया शासितस्य केतुग्रहस्य दिशाम् ऊर्जां च प्रदाति। माता सिद्धिदात्री इत्यस्याः प्रियवर्णः मयूरहरिद्रा अस्ति कथ्यते इति कथ्यते। अज्ञानस्य समाप्तिः दिव्यज्ञानप्रज्ञा प्राप्तिः च सूचयति। माता सिद्धिदात्र्याः भक्ताः तस्याः सम्मानार्थं फलानि, पायसं, पूरिकां, चनकं, नारिकेलं, हल्वां च नैवेद्यानि ददति। देव्याः दिव्य आशीर्वादं याचन्ते। देवी भक्तानाम् अज्ञानं हृत्वा ज्ञानं ददाति इति विश्वासः अस्ति। अस्मिन् मन्त्रेण वयं सर्वे मातरं प्रार्थयामः। या देवी सर्वभूतेषु मां सिद्धिदात्री रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। अद्य श्रीरामनवमी अपि अस्ति। 496 वर्षाणाम् अनन्तरं शिशुः राम अयोध्यानगरस्य स्वस्य जन्मभूम्यां नूतनमन्दिरे स्वस्य जन्मदिनम् आचरितवान्। वयं भाग्यवन्तः यत् तस्य साक्षिणः स्मः। अद्य अपराह्णे प्रायः 12 शिशुरामस्य मूर्तेः ललाटे सूर्यतिलकं संस्थापितः। सफलतया सम्भवं कृतवन्तः वैज्ञानिकाः आयोजनस्य साक्षिणः भवितुं मन्दिरे समागताः। एतत् आयोजनं केवलं रामनवमी दिने एव भविष्यति। भविष्ये प्रतिवर्षम् उच्चप्रतिष्ठितस्य अनेकसंस्थानां वैज्ञानिकानाम् अद्भुतं कार्यम्। अस्माकं हार्दिका कृतज्ञता। श्रीरामनवम्याः अस्मिन् पावनोऽवसरे भगवतः रामस्य कृपया भवतां जीवने नूतनप्रकाशस्य आनन्दस्य च आगमनं भूयात्। रामनवम्याः शुभावसरे भवद्भ्यः सर्वेभ्यः हार्दिक्यः शुभकामनाः। धन्यवादः। धन्यवादः महोदयं प्रति अपि सम्यक्तया अस्माकम् उद्बोधनं कृतवान् अस्यां शालायाम् अस्यां श्रृङ्खलायां चैत्रनवरात्रि उपरि। अन्तते आगत्य महोदयः रामनवम्याः विषये अपि वार्तां कृतवान्। निश्चयेन अद्य मातुः सिद्धिदात्र्या सह अस्माकं श्रीरामनवमी पर्वः अपि चर्चितः अस्ति। तो वयं सर्वे मन्यामहे अपि सम्पूर्णराष्ट्रे। रामस्य विषये किं वदनीयं, यत् किञ्चिदपि वदामि तत् लघु एव भविष्यति, न्यूनमेव भविष्यति। तथापि यस्य प्रकारस्य मर्यादा रामेण निर्वहिता अस्ति अस्माकं समाजे वा अस्माकं लोके, सा सम्माननीया अस्ति च पालनीया अस्ति।
यदि वयं महोदय उक्तवान् कि वयं साक्षी भवामः अधुना अस्माकं प्रेरणापुञ्जः अस्माकं भक्तवत्सलः श्रीरामः मन्दिरे विराजमान् अस्ति। निश्चयेन महोदय एषा वार्ता तु एषा वार्ता गभीरा वार्ता अस्ति, यतोहि ये अपि जनाः आसन् ते सङ्घर्षं कृतवन्तः, ते युद्धं कृतवन्तः वा ते तपः कृतवन्तः। एका वार्ता वयं सर्वदा शृणुमः कि यः वृक्षारोपणं करोति सः सर्वदा तस्य फलं न स्वीकरोति, यतोहि ये अपि अस्माकं पितामहः वृक्षारोपणं कृतवन्तः तेषां फलं वयं स्वीकुर्मः वा वयं खादामः अधुना। तो ये अपि जनाः अस्माकं राममन्दिरस्य कृते युद्धं कृतवन्तः वा स्वरक्तं दत्तवन्तः, स्वप्राणम् आहूतवन्तः, तेषां फलकारणात् एव अद्य रामः स्वमन्दिरे निवासं करोति स्म। और एषा तु दुर्भाग्यपूर्णा वार्ता आसीत् कि रामस्य गृहे एव रामस्य कृते एतावत् पर्यन्तं युद्धं कृतवान्, न्यायालये रामः गतवान्, किमं मन्दिरं तत्र आसीत्। तथापि यदा अस्माकं मुण्डक्य उपनिषत् कथयति सत्यमेव जयते, तो निश्चयेन सत्यस्य जय अभवत् च। अधुना अस्माकं श्रीरामः स्वमन्दिरे विराजमानः अस्ति। अहमपि सूर्यतिलक अभिषेकं दृष्टवान्, अहं तु आश्चर्यचकितं भवान्। अहं चिन्तयामि एषा व्यवस्था अधुना पर्यन्तं उडिशा मध्ये जगन्नाथपुर्यां मन्दिरे आसीत्, और ततः अनुसृत्य एव एषा व्यवस्था अयोध्यायामपि अस्ति। धन्यवादः बालसुब्रह्मण्यं महोदयं प्रति। महोदयं सम्यक्तया मातुः स्वरूपविषये, मातुः सिद्धीनां विषये च, मातुः किमर्थं च कथं फलदायिनी अस्ति, तेषां सर्वं विषये महोदय सम्यक्तया वार्तां कृतवान्। पुनरावृत्ति न कृत्वा अग्रे अहं चलामि। अधुना अहं पीयूषं प्रति निवेदनं करोमि, यत् मञ्चे आगत्य स्ववार्तां स्थापयतु। पीयूष, स्वागतमस्ति भवतः। धन्यवाद वन संचालक महोदय। अहं चिन्तयामि माता उपरि तो सर्वमयभवत्। अद्य रामनवमी अस्ति, तर्हि राम महोदय उपरि किञ्चित् वदामि। और जैसे भवान् राम मंदिर उपरि उक्तवान्, तो कबीर महोदय का दोहा अस्ति, एक राम नाम की लूट है, लूट सके तो लूट, अंत काल पछताएगा जब प्राण जाएंगे छूट, राम का राम एक शब्द में अगर व्याख्या कृतवान तरी राम त्याग, राम इज इक्वल टू त्याग। राम मतलब त्याग अस्ति। राम सर्वम हासिल कृत्वा तरी उसको छोड़ त्यागति। व्यक्तिगत सर्वदा व्यक्तिगत सुख अस्ति महोदय ना इच्छति, और उसको त्यागति। सर्वदा धर्म के लिए लड़े, राम सर्वदा कर्तव्य पालन करोति। कभी केवट के साथ रुदनम करोति, तो कभी शबरी के साथ बेर खादती। से ऊंच नीच का भेद कदापि ना करोति। से जंगल मध्ये जब अस्ति वनवास मध्ये, तो जंगल में अस्ति तो वानर च पशुओं मिलित्वा सेना, क्योंकि तत्समय तो महोदय के पास साधनम नास्ति, तो वानर च पशु माध्यमेन सेना निर्मितमान, और तत्समय सुपर पावर सा अस्ति रावण, उनको महोदय पराजित कृतवान। हम उक्तवान की राम त्याग कृतवान। सीता जैसी पत्नी, अयोध्या जैसा राज्य, अधुना समय तो कोपि जनाः
2 इंच की भूमि न त्यागवान और महोदय अयोध्या जैसा राज्य और 2 सुकुमार बालक और सोने की लंका जिसमें पूर्ण लंका सोने की अस्ति महोदय उसको भी त्यागवान अधुना समय तो जना 2 ग्राम सोना भी ना त्यागवान परंतु महोदय तो संपूर्ण स्वर्ण लंका स अस्ति उनको त्यागति। धन्यवाद। अपि स्वर्णमयी लंका न मे रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। एषः उद्घोषः श्रीरामस्य उद्घोषः आसीत्। यतः एषा स्वर्णमयी लंका हे लक्ष्मणः यः स्वर्णमयी लंका दृश्यमाना अस्ति अस्माकं पार्श्वे अस्ति सा महत्वपूर्णा नास्ति। यतोहि अयोध्या मम मातृभूमिः अस्ति और ये मम मातरः सन्ति तत्र कौसल्या सुमित्रा कैकेय्याः च तेषां कृते अहम् अयोध्यां प्रति गमिष्यामि अयोध्यां पुरीम् अहं प्राप्स्यामि। यदा रामः स्व अयोध्या नगरीतः लंकां प्रति आगतवान् लंकां प्रति तस्मिन् समये सः वनवासं प्रति बहिर्गतवान् तस्मिन् समये रामः अयोध्यायाः मृत्तिकां स्वीकृतवान् अयोध्यायाः मृत्तिकां स्वस्यूते स्थापितवान् और तया सह एव गतवान् और यत्र कुत्रचित् अपि रामः गतवान् प्रातः काले उत्थाय मृत्तिकाय पूजनं करोति स्म यतोहि अयोध्या भूमिः रामस्य कृते मातृभूमिः आसीत्। वयं सर्वे जानीमः अधुना अस्माकं देशे वा अस्माकं समाजे ब्रेन ड्रेन इत्यस्य बहु अधिका एका समस्या चलायमाना अस्ति। ये अपि छात्राः अस्माकं IITs मध्ये पठन्ति एम्स मध्ये अध्ययनं कुर्वन्ति ते सर्वम् अत्र कुर्वन्ति अत्र सर्वकारस्य धनेन संसाधने एक्सपेरिमेंट्स कुर्वन्ति च किन्तु तत् अध्ययन पश्चात् ते विदेशे गत्वा कार्यं कुर्वन्ति। अस्माकम् अब्दुल कलाम वर्यः अपि आसीत् अस्माकम् एकादशतमः राष्ट्रपतिः तस्य कृते अपि अनेक प्रपोजल्स आगतवन्तः कि भवान् निश्चयेन अमेरिका देशे आगच्छतु अत्र नासा मध्ये कार्यं करोतु किन्तु अहं चिन्तयामि कि यत् APJ अब्दुल कलाम वर्यः अपि रामात् प्रभावितः आसीत् सः अपि उक्तवान् जनै जन्मभूमिश्च स्वर्गादपि गरीयसी च भारते भूत्वा एव भारतस्य मिसाइल मध्ये कार्यं कृतवान् च अधुना मिसाइल मैन ऑफ इंडिया इति नाम्ना सः प्रचलितः अस्ति अस्माकं प्रथम पदम् अलङ्कृतवान् प्रथम राष्ट्रपति पदम् अलङ्कृतवान्। अतः ये अपि मित्राणि एतस्याः संलापशालायाः श्रवणपानं करिष्यन्ति तेषां प्रति अनुरोधम् अस्ति अयि भो या मातृभूमिः अस्माकं कृते जलं दत्तवती अन्नं दत्तवती संसाधनं दत्तवती किं धनमेव सर्वमस्ति वा संसाधनमेव सर्वमस्ति वा यदि अस्माकं देशे ऑपर्चुनिटीज नास्ति कोऽपि कथ्यते संस्कृतभाषा मध्ये ऑपर्चुनिटीज नास्ति अस्तु नास्ति तर्हि कः निर्माणं करिष्यति। इकोनॉमिक्स मध्ये अधुना बहु ऑपर्चुनिटीज सन्ति तो कोऽपि जनः आसीत् न यः निर्माणं कृतवान्। अतः अहं चिन्तयामि ये अपि संस्कृत क्षेत्रे जनाः कार्यरताः सन्ति तेषां भूमिका बीजारोपणस्य भूमिका अस्ति। फलं वयं न प्राप्स्यामः फलम् अस्माकं आगामी ये अपि अस्माकम् आगामी भविष्यनेतारः भविष्यन्ति न ते फलं प्राप्स्यन्ति। अतः निश्चयेन बीजारोपणं सम्यक्तया करणीयम्। यदि यथा बहु सम्यक्तया पीयूषः रामस्य विषये वार्तां कृतवान् रामस्य चरित्रे तु भिन्न भिन्न कथाः समागताः सन्ति और तेषां कथा वयमपि अग्रे गत्वा चर्चां करिष्यामः। अधुना अग्रे चलनीय अनेक वक्तारः अस्माभिः सह समागताः सन्ति। अधुना अहं गर्व महोदयं प्रति निवेदनं करोमि कृपया आगत्य स्वोद्बोधनं कारयन्तु। धन्यवाद आदर्श महोदय। बहु विशेषा अस्माकं श्रृङ्खला चलति और अद्य वयम् अन्तिमे दिवसे स्मः सर्वे तो किञ्चित् यथा भवान् उक्तवान् कि साधना एव प्रतीयते और अद्य सिद्धिं वयं प्राप्नुमः तर्हि मातुः स्वरूपं किमस्ति और सा यदि सिद्धिविषये वयं वार्तां करिष्यामः तर्हि सिद्धयः आगच्छन्ति तस्य विषये उपरि अपि वार्ता चलति सम्यक्तया। मातुः सम्बन्धित यः अपि कथा वर्तते तस्मिन् विषये अपि वार्ता चलति एव।
यदि यथा भवान् उक्तवान् कि ये अपि माण्डुक्यपुराणे वर्णिताः सन्ति तस्मिन् उपरि अपि किञ्चित् अवबोधनं भवेत्, तर्हि अहं किञ्चित् एव जानामि, भवान् अग्रे योजयतु तत्र तस्मिन् मध्ये। तो यदपि अहं किञ्चित् पठितवान्, तर्हि यत् प्रथमम् अस्ति अणिमा, तत्र अस्ति यत् अणिमा सिद्धिः अस्ति कि अणु इव सूक्ष्म यः भवितुं शक्यते तस्य पार्श्वे अणिमा सिद्धिः भवति। और यः पर्वतः इव विशालः अपि भवितुं शक्यते तस्य कृते महिमा सिद्धिः अस्ति। गरिमा सिद्धिमध्ये किं भवति, यः अपि एतत् सिद्ध्यां निपुणः अस्ति तर्हि सः स्वभारं बहु गुरु कर्तुं शक्यते, हेवी इति। और लघिमा मध्ये बहु हल्का लाइट कर्तुं शक्यते। प्राप्ति भवति यत् सः कुत्रापि सर्वत्र एव सुलभतया गन्तुं शक्यते, तस्य पार्श्वे एतत् सिद्धिः आगमिष्यति। प्राकाम्य इति विषये भवति कि यः अपि तस्य इच्छा अस्ति, यदपि मनसि सः चिन्तयति तस्य पूर्ति अपि सः कर्तुं शक्नोति प्रकाम्य सिद्धिमध्ये। ईशित्व सिद्धिः अस्ति, यथा सः कोऽपि प्राणिनां वा वस्तूनां तस्य नियन्त्रणं कर्तुं शक्यते, तस्य ईश्वरत्वं स्थापितं कर्तुं शक्यते। और अन्तिमे अष्टे वशित्व सिद्धिमध्ये यः अपि वस्तु वा प्राणी अस्ति तस्य वश सः कर्तुं शक्यते। और एवम् अस्ति, भवान् अग्रे योजयतु, अत्र यः अपि शेषः अस्ति। और तर्हि यथा देवीपुराणे वार्ता गच्छति, जनाः अत्र उक्तवन्तः यत् शिवः मातुः कृपया एव सर्वं सिद्धि प्राप्तं कृतवान्, अपि च तस्य अर्धः भागः देवी स्वरूपम् अस्ति, तो अर्धभाग माता सिद्धिदात्री एव अस्ति। और तस्य कृते शिवस्य नाम अर्धनारीश्वर इति प्रसिद्धः अस्ति। अग्रे यदि वयं पश्यामः कि यः अपि सिद्धिदात्री मातुः भक्तः भवति, तर्हि सा, तो यदि वयं नाम एव पश्यामः तो सिद्धि तस्या या दात्री अस्ति सा एव सिद्धिदात्री अस्ति। तो प्रायः भक्तानां यः अपि इच्छा वर्तते वा यः अपि वरं सः वाञ्छति तस्य पूर्ति माता करोति। तो अत्र वार्ता द्वयम् अस्ति। एकं तु अस्ति कि यः अपि भक्तस्य कामना अस्ति तस्य वरदानं माता ददाति, एकम्। और द्वितीयम् एतत् अपि अस्ति कि यः अपि मातुः भक्तः भवति तस्य सर्वकामनाः एव पूर्णाः भविष्यन्ति, यतोहि तस्य मनसि कोऽपि कामनाशेषः एव न भवति। एतत् द्वितीया वार्ता। तो प्रायः किं भवति, यावत् मनसि कोऽपि इच्छा वर्तते, कोऽपि वरप्राप्त्याः इच्छा वर्तते, तर्हि किं भवति, तावत् पर्यन्तम् एव मनसि किञ्चित् कोलाहलं चलति, प्रार्थना जनाः कुर्वन्ति। परन्तु यदा यः अपि वरस्य इच्छा सः करोति, यदि तस्य निवारणं भवति तर्हि भक्तः शान्तः भविष्यति। यतोहि अधुना यदि कोऽपि इच्छा न वर्तते तर्हि सः किं करिष्यति। तो प्रायः यदा यः अपि अस्माकम् इच्छा वर्तन्ते तस्य निवारणं भवति, तर्हि भक्तः अधुना आध्यात्मिक प्रगति कर्तुं शक्यते। केवलं
आध्यात्मिक यात्रा तदा एव प्रारम्भः भवति यदा यः अपि इच्छा वा यः अपि कामना वर्तते मातुः भगवतेन, तो यदा तस्य निवारणं भवति तदा एव वयम् आध्यात्मिकमार्गे प्रसारिताः भवामः। एतत् अस्ति। और माता यः अपि भक्तः भवति मातुः तस्य एतत् स्थिति सा करोति कि अधुना सः आध्यात्मिक मार्गे गन्तुं शक्यते। और यथा चत्वारि हस्ताः सन्ति मातुः, चक्रः अस्ति, शङ्खः अस्ति, गदा अस्ति, कमलम् अस्ति, तो बहु सम्यक् रूपेण दृश्यते माता। और अधुना अहम् अन्ते श्लोकः उक्त्वा विरमामि। यत् सिद्धगन्धर्वयक्षा घैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदायिनी। धन्यवादः। अति उत्तमम्। निश्चयेन उत्तमम् उद्बोधनं महोदयेन कृतं। या वार्ता अतीव प्रभाविता वार्ता आसीत्, सा वार्ता एवं वार्ता आसीत् तत्र कामनायाः समाप्ते एव। तो अस्माकं साहित्ये जितेन्द्रियः एकः शब्दः प्रयुज्यमानः अस्ति, अर्थात् जितानि इन्द्रियाणि येन सह, अर्थात् येन बालकेन वा यया महोदयया स्व इन्द्रियाणि जितानि ते जितेन्द्रियः सन्ति इति। तो अहं चिन्तयामि कि मातुः आराधनातः वयम् एतत् स्वीकर्तुं शक्नुमः कि वयम् अस्माकं जितेन्द्रियस्य वशे न भूत्वा अपितु अस्माकं जितेन्द्रियः अस्माकं वशे भविष्यन्ति। मित्राणि, यथा गर्भः उक्तवान्, अष्टसिद्धेषु अन्ते आगच्छति वशित्वम्। वशित्वमध्ये अहम् एतत् एव योजयितुम् इच्छामि यत् ये अपि अस्माकं पञ्च कर्म इन्द्रियाः सन्ति, पञ्च ज्ञान इन्द्रियाः सन्ति, ते अस्माकं वशे भवेत्। वार्ता रामस्यापि वार्ता भवति एव। अस्माकं रामायणशृङ्खलायां वयम् उपस्थापनं कृतवन्तः रावणः किमर्थं युद्धे पराजितं जातं। रामः किमर्थं युद्धे प्रबलः जातः, जितवान् रामः, यतोहि रामः इच्छासु मुक्तः आसीत्, रावणः इच्छासु लिप्तः आसीत्। रामः इन्द्रियाणां नेता आसीत्, अपितु रावणः इन्द्रियासु लिप्तः च इन्द्रियाय दासः वर्तते स्म। तो ये अपि इन्द्रियाय राजा भविष्यति, तेषामेव जयः, तेषाम् एव उद्घोषः, तेषाम् एव कीर्तिः सर्वेस्मिन् विषये जागृता भविष्यति। और एतस्याः सिद्धिदात्री साक्षात् वयं द्रष्टुं शक्नुमः। कोऽपि एकः देवः वा कोऽपि एकः उदाहरणः, तर्हि सः उदाहरणः हनुमान् अस्ति। हनुमान् अष्टसिद्धिदात्री, हनुमान् अष्टसिद्धः सिद्धं कृतवान् स्वजीवने। यथा अणिमा अस्ति, यथा गर्भः उक्तवान् कि अणुना सदृश रूपं धारयितुं शक्नुमः। रामायणे अनेकेस्मिन् स्थाने हनुमान् लघुरूपं धारयित्वा कार्यं कृतवान्। महिमा अर्थात् दीर्घाकारं धारयित्वा कार्यं कर्तुं शक्नोति। वयं सर्वे जानीमः अशोकवाटिकायां महोदय बहु दीर्घरूपं धारणं कृतवान्। विभिन्नेषु स्थानेषु दीर्घं रूपं धारयित्वा स्वशक्तीनां प्रयोगं कृतवान्। गरिमा अर्थात् भारयुक्तः, यथा वयं सर्वे जानीमः कि भीमः बहु घमण्डी इत्युक्ते अहङ्कारी आसीत् स्वबलम् उपरि। एकदा हनुमान् मार्गे उपविष्टवान्, स तं प्रति आवाहनं कृतवान्, आगत्य मम पुञ्छमेव उपरि करोतु तर्हि अहं जानामि। तो सः पुञ्छः अपि कियत् भारयुक्तः आसीत् वयं ज्ञातुं शक्नुमः। लघिमा भारमुक्तः, बहु हल्का हो जाना इति भावः अपि हनुमतः वयं स्वीकर्तुं शक्नुमः। तो एते सर्वे सिद्ध्याः सन्ति, तेषां साक्षात् दर्शनं हनुमते हनुमत्सु भवितुं शक्यते एव। बहु सम्यक्तया गर्वम् उक्तवान् अत्र। अहं केवलम् एकमेव वार्ता उक्त्वा विरमामि। मित्राणि, अस्माकं सिद्धिः किमस्ति? वयं संस्कृत विवक्षवः स्मः, वयं संस्कृत ज्ञातारः न साधकाः स्मः, भक्ताः स्मः। मित्राणि, अस्माकं सिद्धिः अस्ति संस्कृत भाषायां प्रवीणता। या संस्कृत भाषा अधुना भारते आगच्छति शनैः, तस्य प्रबलगतया बहु सम्यक्तया बहु शीघ्रतया एव संस्कृत भाषा जनभाषारूपेण कण्ठभाषारूपेण प्रचलिता भवेत् इति एव अस्माकं सिद्धिः वर्तते। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु
मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादः सर्वेभ्यः। धन्यवादः महोदय। धन्यवादः। धन्यवाद। पुनर्मिलामः। शुभरात्रि। श्याम आमां पुनः पुनर्मिलामः। धन्यवादः।